नमो अरिहन्ताणां नमो सिद्धाणां नमो आयर्याणां नमो वज्रायाणां नमो लोये सवसाहूणां एषो पञ्चनमोक्कारो सौवपावपणाशनो मङ्गलानं च सौवेसि परमं हवै मङ्गलम्। नमो अरिहन्ताणां नमो सिद्धाणां नमो आयर्याणां नमो वज्रायाणां नमो लोये सवसाहूणां एषो पञ्चनमोक्कारो सौवपावपणाशनो मङ्गलानं च सौवेसि परमं हवै मङ्गलम्। नमो अरिहन्ताणां नमो सिद्धाणां नमो आयर्याणां नमो वज्रायाणां नमो लोये सवसाहूणां एषो पञ्चनमोक्कारो सौवपावपणाशनो मङ्गलानं च सौवेसि परमं हवै मङ्गलम्। नमो अरिहन्ताणां नमो सिद्धाणां नमो आयर्याणां नमो वज्रायाणां नमो लोये सवसाहूणां एषो पञ्चनमोक्कारो सौवपावपणाशनो मङ्गलानं च सौवेसि परमं हवै मङ्गलम्। नमो अरिहन्ताणां नमो सिद्धाणां नमो आयर्याणां नमो वज्रायाणां नमो लोये सवसाहूणां एषो पञ्चनमोक्कारो सौवपावपणाशनो मङ्गलानं च सौवेसि परमं हवै मङ्गलम्। नमो अरिहन्ताणां नमो सिद्धाणां नमो आयर्याणां नमो वज्रायाणां नमो लोये सवसाहूणां एषो पञ्चनमोक्कारो सौवपावपणाशनो मङ्गलानं च सौवेसि परमं हवै मङ्गलम्। नमो अरिहन्ताणां नमो सिद्धाणां नमो आयर्याणां नमो वज्रायाणां नमो लोये सवसाहूणां एषो पञ्चनमोक्कारो सौवपावपणाशनो मङ्गलानं च सौवेसि परमं हवै मङ्गलम्। नमो अरिहन्ताणां नमो सिद्धाणां नमो आयर्याणां नमो वज्रायाणां नमो लोये सवसाहूणां एषो पञ्चनमोक्कारो सौवपावपणाशनो मङ्गलानं च सौवेसि परमं हवै मङ्गलम्। नमो अरिहन्ताणां नमो सिद्धाणां नमो आयर्याणां नमो वज्रायाणां नमो लोये सवसाहूणां एषो पञ्चनमोक्कारो सौवपावपणाशनो मङ्गलानं च सौवेसि परमं हवै मङ्गलम्। नमो अरिहन्ताणां नमो सिद्धाणां नमो आयर्याणां नमो वज्रायाणां नमो लोये सवसाहूणां एषो पञ्चनमोक्कारो सौवपावपणाशनो मङ्गलानं च सौवेसि परमं हवै मङ्गलम्। नमो अरिहन्ताणां नमो सिद्धाणां नमो आयर्याणां नमो वज्रायाणां नमो लोये सवसाहूणां एषो पञ्चनमोक्कारो सौवपावपणाशनो मङ्गलानं च सौवेसि परमं हवै मङ्गलम्।
नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वज्जायाणं नमो लोये सवसाहुणं एषो पञ्चनमोक्कारो सौवपावपणाशनो मङ्गलानं च सौवेसि परमं हवै मङ्गलम्।